गंध पुष्प धूप दीप नैवेद्यम बोला गंध पुष्प धूप दीप नैवेद्यम परिकल्पयामि सर्वोपचारार्थे अनंत कोटि नमस्कारान् समर्पयामि। अब ले लो। ओम श्री गणेशाय नमः। ओम श्री गणेशाय नमः। ओम श्री सांब सदाशिवाय नमः। ओम श्री सांब सदाशिवाय नमः। श्री शिव महापुराणम। श्री शिव महापुराणम। प्रथमा विद्येश्वर संहिता। प्रथमा विद्येश्वर संहिता। अथ प्रथमोऽध्यायः। आद्यन्त मंगलमजात समान भाव। आद्यन्त मंगलमजात समान भाव। मार्यं तमीशमजरामरमात्मदेवं पंचाननं प्रबल पंच विनोदशीलं संभावये मनसि शङ्करमम्बिकेशं व्यास उवाच धर्मक्षेत्रे महाक्षेत्रे गंगाकालिंदी संगमे प्रयागे परमे पुण्ये ब्रह्मलोकस्य वर्त्मनि मुनयः संशितात्मानः सत्यव्रतपरायणाः महौजसो महाभागा महासत्रं वितेनिरे तत्र सत्रं समाकर्ण्य व्यासशिष्यो महामुनिः आजगाम मुनीन् द्रष्टुं सूतः पौराणिकोत्तमः तं दृष्ट्वा सूतमायान्तं हर्षिता मुनयस्तदा चेतसा सुप्रसन्नेन पूजां चक्रुर्यथाविधि ततो विनय संयुक्ताः प्रोचुः साञ्जलयश्च ते साञ्जलयच्छते सुप्रसन्ना महात्मानः स्तुतिं कृत्वा यथाविधि रोमहर्षण सर्वज्ञ भवान् वै भाग्यगौरवात् पुराण विद्यामखिलां व्यासात् प्रत्यर्थमीवान् तस्मादाश्चर्यभूतानां कथानां त्वं हि भाजनम् रत्नानामुरुसाराणां रत्नाकर इवार्णवः यच्च भूतं च भव्यं च यच्चान्यद् वस्तु वर्तते न त्वया विदितं किञ्चित् त्रिषु लोकेषु विद्यते त्वं मद्दिष्टवशादस्य दर्शनार्थमिहागतः कुर्वन् किमपि न श्रेयो न वृथा गन्तुमर्हसि तत्त्वं श्रुतं स्मनः सर्वं पूर्वमेव शुभाशुभम् न तृप्तिमधिगच्छामः श्रवणेच्छामुहुर्मुहुः इदानीमेकमेवास्ति श्रोतव्यं सूतसन्मते तद्रहस्यमपि ब्रूहि यदि तेऽनुग्रहो भवेत् यदि तेऽनुग्रहो भवेत् प्राप्ते कलियुगे घोरे नराः पुण्यविवर्जिताः दुराचाररताः सर्वे सत्यवार्ता पराङ्मुखाः परापवादनिरताः परद्रव्याभिलाषिणः परस्त्रीशक्तमनसः परहिंसा परायणाः
परायणाः देहात्मदृष्टयो मूढा नास्तिका पशुबुद्धयः देहात्मदृष्टयो मूढा नास्तिका पशुबुद्धयः मातृपितृकृतद्वेषा स्त्रीदेवाः कामकिङ्कराः मातृपितृकृतद्वेषा स्त्रीदेवाः कामकिङ्कराः विप्रालोभग्रहग्रस्ता वेदविक्रयजीविनः विप्रालोभग्रहग्रस्ता वेदविक्रयजीविनः धनार्जनार्थमभ्यस्त विद्यामदविमोहिताः धनार्जनार्थमभ्यस्त विद्यामदविमोहिताः त्यक्तस्वजातिकर्माणः प्रायशः परवञ्चकाः त्यक्तस्वजातिकर्माणः प्रायशः परवञ्चकाः त्रिकालसन्ध्यया हीना ब्रह्मबोधविवर्जिताः त्रिकालसन्ध्यया हीना ब्रह्मबोधविवर्जिताः तदयाः पण्डितं मन्याः स्वाचारव्रतलोपकाः तदया पण्डितं मन्याः स्वचारव्रतलोपकाः स्वाचारव्रतलोपकाः स्वाचारव्रतलोपकाः कृष्युद्यमरता क्रूरस्वभावा मलिनाशयाः कृत्युद्यमरता क्रूरस्वभावमलिनाशनाः मलिनाशयाः कृत्युद्यमसरता क्रूर कृष्युद्यमरता क्रूरस्वभावा मलिनाशयाः कृष्युद्यमरता क्रूरः स्वभावमलिनाशयाः क्षत्रियाश्च तथा सर्वे स्वधर्मत्यागशीलिनः क्षत्रियाश्च तथा सर्वे स्वधर्मत्यागशीलिनः सत्सङ्गापापरता व्यभिचारपरायणाः सत्सङ्गा पापरता व्यभिचारपरायणाः अशूरा अर्णप्रीता पलायनपरायणाः असुरा अरणप्रीताः पलायनपरायणाः कुचौरवृत्तयः शूद्राः कामकिङ्करचेतसः कुचोरवृत्तयः शूद्रा कामकिङ्करचेतसः शस्त्रास्त्रविद्यया हीना धेनुविप्रावनोज्झिताः शस्त्रार्थविद्यया हीना धेनुविप्रावनोज्झिताः शरण्यावनहीनाश्च कामिन्यूतिमृगा सदा शरण्यावनहीनाश्च कामिन्यूतिमृगा सदा प्रजापालनसन्नद्धविहीना भोगतत्पराः प्रजापालनसद्धर्मविहीना भोगतत्पराः प्रजासंहारका दुष्टा जीवहिंसाकरा मुदा प्रजासंहारका दुष्टा जीवहिंसाकरा मुदा वैश्या संस्कारहीनास्ते स्वधर्मत्यागशीलिनः वैश्या संस्कारहीनास्ते स्वधर्मत्यागशीलिनः उपथास्वार्जनरतास्तुलाकर्म कुवृत्तयः कुबुधा स्वार्जनरतास्तुलाकर्म कुवृत्तयः गुरुदेवद्विजातीनां भक्तिहीना कुबुद्धयः गुरुदेवद्विजातीनां भक्तिहीना कुबुद्धयः अभोजितद्विजाप्रायः कृपणा बद्धमुष्टयः अभोजितद्विजप्रायः कृपणाबद्धमुष्टयः कामिनीचारभावेषु सुरता मलिनाशयाः कामिनीजारभावेषु सरता मलिनाशयाः लोभमोह विचेतस्का पूर्तादिषु वृषोज्झिताः लोभमोह विचेतस्का पूर्वादिषु वृषोज्झिताः तद्वच्छूद्राश्च ये केचित् ब्राह्मणाचार तत्पराः तद्वत्शूद्राश्च ये केचित् ब्राह्मणाचार तत्पराः उज्ज्वलाकृतयो मूढा स्वधर्मत्यागशीलिनः उज्ज्वलाकृतयो मूढा स्वधर्मत्यागशीलिनः कर्तारस्तपसां भूयो द्विजतेजोपहारकाः कर्तारस्तपसां भूयो द्विजित्तेजोपहारकाः शिष्वल्पमृत्युकाराश्च मन्त्रोच्चारपरायणाः स्विस्वल्पमृत्युकाराश्च मन्त्रोच्चारपरायणाः शालग्रामशिलादीनां पूजका होमतत्पराः कालग्रामशिलादीनां पूजका होमतत्पराः प्रतिकूलविचाराश्च कुटिला द्विजदूषकाः प्रतिकूलविचाराश्च कुटिला द्विजदूषकाः धनवन्तः कुकर्माणो विद्यावन्तो विवादिनः धनवन्तः कुकर्माणो विद्यावन्तो विवादिनः आख्यानोपासनाधर्म वक्तारो धर्मलोपकाः आख्यानोपासनो धर्म वक्तारो धर्मलोपकाः सुभूपाकृतयो दम्भा सुदातारो महामदाः शुभोपाकृतयो दम्भा सुदातारो महामदाः विप्रादीन् सेवकान् मत्वा मन्यमानां निजं प्रभुं विप्रादीन् सेवकान् मत्वा मन्यमाना निजं प्रभुम् मन्यमाना निजं प्रभुं मन्यमाना निजं प्रभुम् स्वधर्मरहिता मूढा शङ्करा क्रूरबुद्धयः स्वधर्मरहिता मूढा शङ्करा क्रूरबुद्धयः महाभिमानिनो नित्यं चतुर्वर्णविलोपकाः महाभिमानिनो नित्यं चतुर्वर्णविलोपकाः
सुकुलीनान् निजान् मत्वा चतुर्वर्णैर्विवर्तनाः कुलीनान् निजान् मत्वा चतुर्वर्णैर्विवर्तनाः सर्ववर्णभ्रष्टकरा मूढा सत्कर्मकारिणः सर्ववर्णभ्रष्टकरा मूढा सत्कर्मकारिणः स्त्रियश्च प्रायशो भ्रष्टा भर्तृवज्ञानकारिकाः स्त्रियश्च प्रायशो भ्रष्टा भर्तव्ज्ञानकारिकाः श्वशुरद्रोहकारिण्यो निर्भया मलिनाशनाः सुरद्रोहकारिण्यो निर्भया मलिनाशनाः कुहावभावनिरता कुशीला स्मरविह्वलाः कुहावभावनिरता कुशीला स्मरविह्वलाः जारसङ्गरता नित्यं स्वस्वामी विमुखास्तथा जारसङ्गरता नित्यं स्वस्वामी विमुखास्तथा तनया मातृपित्रोश्च भक्तिहीना दुराशयाः तनया मातृपितॄश्च भक्तिहीना दुराशयाः अविद्यापाठका नित्यं रोगग्रहितदेहकाः अविद्यापाठका नित्यं रोगग्रसितदेहकाः रोगग्रसितदैहिकाः रोगग्रसितदेहकाः एतेषां नष्टबुद्धीनां स्वधर्मत्यागशीलिनाम् एतेषां नष्टबुद्धीनां स्वधर्मत्यागशीलिनां परलोकेऽपीह लोके कथं सूतगतिर्भवेत् परलोकेऽपीह लोके कथं सूतगतिर्भवेत् इति चिन्ताकुलं चित्तं जायते सततं हिनः इति चिन्ताकुलं चित्तं जायते सततं हिनः परोपकारसदृशो नास्ति धर्मोपरः खलु परोपकारसदृशो नास्ति धर्मोपरः खलु लघूपायेन येनैषां भवेत् सद्यो घनाशनम् लघूपायेन येनेषां भवेत् सद्यो घनाशनम् सर्वसिद्धान्तवित्त्वं हि कृपया तद्वदाधुना सर्वसिद्धान्तवित्तं हि कृपया तद्वदाधुना व्यास उवाच व्यास उवाच इत्याकर्णवचस्तेषां मुनीनां भावितात्मनाम् इत्याकर्णवचस्तेषां मुनीनां भावितात्मनां मनसा शङ्करं श्रुत्वा सूतः प्रोवाच तान् मुनिः मनसा शङ्करं स्मृत्वा सूतः प्रोवाच तान् मुनिः इति श्रीशिवमहापुराणे इति श्रीशिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां प्रथमायां विद्येश्वरसंहितायां मुनिप्रश्नवर्णनं नाम मुनिप्रश्नवर्णनं नाम प्रथमोऽध्यायः प्रथमोऽध्यायः श्रीसाम्ब सदाशिवार्पणमस्तु श्रीसाम्ब सदाशिवार्पणमस्तु। धन्योस्मि कृतकृत्योस्मि भवद्भिः करुणात्मभिः। गुरुदेव आपकी कृपा निरंतर मेरे ऊपर बरस रही है। आप एक समर्थ अधिकारी सद्गुरु हैं। आपकी कृपा से ये ग्रंथ मेरा पूर्ण होगा और पुष्कर में गुरुजी एक बार में इसका मूल पारायण शिव जी को जो आपने मंदिर बनाया है वहाँ सुनाने की इच्छा एक बार है। जो तुम्हारी इच्छा हो।